रामचन्द्राय जनकराजजामनोहराय मामकाभीष्टदाय महितमङ्गलम्। रामचन्द्राय जनकराजजामनोहराय मामकाभीष्टदाय महितमङ्गलम्। कोसलेशाय मन्दहासदासपोषणाय वासवादिविनुतसद्वराय मङ्गलम्। कोसलेशाय मन्दहासदासपोषणाय वासवादिविनुतसद्वराय मङ्गलम्। चारुकुङ्कुमोपेतचन्दनादिचर्चिताय हारकटकशोभिताय भूरिमङ्गलम्। चारुकुङ्कुमोपेतचन्दनादिचर्चिताय हारकटकशोभिताय भूरिमङ्गलम्। ललितरत्नकुण्डलाय तुलसीवनमालिकाय जलजसदुषदेहाय चारुमङ्गलम्। ललितरत्नकुण्डलाय तुलसीवनमालिकाय जलजसदुषदेहाय चारुमङ्गलम्। देवकीसुपुत्राय देवदेवोत्तमाय भावजागुरुवराय भव्यमङ्गलम्। देवकीसुपुत्राय देवदेवोत्तमाय भावजागुरुवराय भव्यमङ्गलम्। पुण्डरीकाक्षाय पूर्णचन्द्राननाय अण्डजातवाहनाय अतुलमङ्गलम्। पुण्डरीकाक्षाय पूर्णचन्द्राननाय अण्डजातवाहनाय अतुलमङ्गलम्। विमलरूपाय विविधवेदान्तवेद्याय सुमुखचित्तकामिकाय शुभगमङ्गलम्। विमलरूपाय विविधवेदान्तवेद्याय सुमुखचित्तकामिकाय शुभगमङ्गलम्। रामदासाय मृदुलहृदयकमलवासाय स्वामि भद्रगिरिवराय सर्वमङ्गलम्। रामदासाय मृदुलहृदयकमलवासाय स्वामि भद्रगिरिवराय सर्वमङ्गलम्। स्वामि भद्रगिरिवराय सर्वमङ्गलम्। जय श्रीराम। राम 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 नाम तारकं राम कृष्ण वासुदेव भक्तिमुक्तिदायकं। राम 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 नाम तारकं राम कृष्ण वासुदेव भक्तिमुक्तिदायकं। जानकी मनोहरं सर्वलोकनायकं जानकी मनोहरं सर्वलोकनायकं शङ्करादिसेव्यमानपुण्यनामकीर्तनं शङ्करादिसेव्यमानपुण्यनामकीर्तनं। राम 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 नाम तारकं राम कृष्ण वासुदेव भक्तिमुक्तिदायकं। वीरशूरवन्दितं रावणादिनाशकं वीरशूरवन्दितं रावणादिनाशकं आञ्जनेय जीवनाम राजमन्त्ररूपकं आञ्जनेय जीवनाम राजमन्त्ररूपकं। राम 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 नाम तारकं राम कृष्ण वासुदेव भक्तिमुक्तिदायकम्। जय श्रीराम। राम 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 जय राम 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 जय राम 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 राम। दशरथनन्दन राम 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 दशमुखमर्दन राम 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 दशरथनन्दन राम राम राम। दशमुखमर्दन राम राम राम। पशुपतिरञ्जन राम राम राम। पापविमोचन राम राम राम। पशुपतिरञ्जन राम राम राम। पापविमोचन राम राम राम। राम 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 जय राम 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 राम। अनाथरक्षक राम राम राम। आपद्बान्धव राम राम राम। अनाथरक्षक राम राम राम। आपद्बान्धव राम राम राम। मैथिलीनन्दन राम राम राम। मारुतिवन्दित राम राम राम। मैथिलीनन्दन राम राम राम। मारुतिवन्दित राम राम राम। राम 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 जय राम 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 राम। राम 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 जय राम రామ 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 రామ. ఇవన్నీ మా విషు కోసం డైలీ భజన టైంలో వాడుతూ ఉంటాము. సో మాకు అంత ఫ్లూయెంట్గా వచ్చేసినాయి. ఇంకా విషు కూడా వాడతాడు, నేను ఎక్కడ ఆపితే అక్కడ నుంచి వాడతాడు. బట్ అన్ని ముక్కలు ముక్కలుగా వాడతాడు అనమాట. వాడికి పూర్తిగా రాదు కదా, ఇంకా 2 years కాబట్టి కంప్లీట్గా వాడడం రాదు. ఈరోజు వాడితోటే ఒక పాట వాడిపిద్దాము అనుకున్నా, బట్ వినడు. బట్ అప్పుడైతే వాడతారు పిల్లలు, మనకు అవసరం ఉన్నప్పుడు వాడరు. మీకు ఈ భజన పాటలు నచ్చితే లైక్ చేయండి, ఎవరైనా నేర్చుకోవాలనిపిస్తే వాళ్ళకి షేర్ చేయండి. అండ్ ఎలా వాడినో కామెంట్ చేయడం మాత్రం మర్చిపోవద్దు. అండ్ ఇలాంటి మంచి మంచి పాటల కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. Thank you.